नमस्कारः। दशमकक्ष्यायाः मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं तृतीयाभ्यासस्य ख-भागं पठामः। अस्मिन् भागे वयं द्विगुसमासं पठामः। द्विगुसमासः इत्युक्ते किम्? यस्य समासस्य पूर्वपदं संख्यावाचकं भवति, उत्तरपदं च संज्ञापदं भवति, सः समासः द्विगुसमासः इति कथ्यते। उदाहरणं यथा पञ्चपात्रम् इति। अस्मिन् समस्तपदे पूर्वपदं पञ्च इति संख्यावाचकं पदं वर्तते। समाहारः इत्युक्ते किम्? समाहारः इत्युक्ते समूहः इति। यथा अत्र पञ्चपात्राणि सन्ति। एतानि सर्वाणि पात्राणि पृथक् पृथक् सन्ति। अधुना एतानि पात्राणि समूहे स्थापयामः। एतेषां पात्राणां समूहः एव समाहारः इति कथ्यते। अतः विग्रहवाक्यं भवति पञ्चानां पात्राणां समाहारः इति। यदा पात्राणां समाहारः क्रियते तदा समस्तं पदं भवति पञ्चपात्रम् इति। पञ्चपात्रम् इति समस्तपदम् एकवचने भवति। अस्य समस्तपदस्य द्विवचनं बहुवचनं च कदापि न भवति। अतः एव उक्तं खलु समस्तपदम् एकवचने एव भवति इति। द्विगुसमासस्य समस्तपदं समाहारस्य द्योतकम् एकवचनान्ते स्त्रीलिङ्गे नपुंसकलिङ्गे च भवति। एवमेव पञ्चानां गवां समाहारः पञ्चगवम् इति। पञ्चानां वटानां समाहारः पञ्चवटी इति। त्रयाणां लोकानां समाहारः त्रिलोकी इति। पञ्चवटी त्रिलोकी इत्यत्र ईकारान्तस्त्रीलिङ्गत्वं कथं भवति? अकारान्तशब्दः द्विगुसमासे ईकारान्तस्त्रीलिङ्गः भवति। यथा पञ्चवट इति मूलशब्दः वर्तते। पञ्चवट इत्यस्य अन्तिमवर्णः अ इति वर्तते। यथा पञ्चवट् अ इति। अतः अत्र अकारस्य स्थाने ई इति भवति। अतः समस्तपदं भवति पञ्चवट् ई अर्थात् पञ्चवटी इति। एवमेव त्रिलोक् अ इति मूलशब्दः वर्तते। अकारस्य स्थाने ई इति भवति। अतः समस्तपदं भवति त्रिलोक् ई अर्थात् त्रिलोकी इति। कदाचित् अत्र शङ्का भवति यत् पञ्चपात्रम् इति समस्तपदे अकारस्य स्थाने ईकारः किमर्थं न भवति इति। द्विगुसमासे अयं नियमः अस्ति यत् पात्रं, युगं, भुवनम् इत्यादिशब्दानाम् अकारस्य स्थाने ईकारः न भवति। अतः एते अकारान्तशब्दान्ताः पञ्चपात्रं, चतुर्युगं, त्रिभुवनम् इति नपुंसकलिङ्गे भवन्ति। अधुना अत्र प्रदत्तानां समस्तपदानां विग्रहपदेन सह मेलनं कुर्मः। अत्र समस्तपदानि एतानि सन्ति: सप्ताहः, शताब्दी, त्रिपथम्, चतुष्पथम्, पञ्चनदम् इति। विग्रहवाक्यानि एतानि सन्ति: चतुर्णां पथां समाहारः, पञ्चानां नदीनां समाहारः, सप्तानाम् अहनां समाहारः, शतस्य अब्दानां समाहारः, त्रयाणां पथां समाहारः इति। अधुना समस्तपदानां मेलनं विग्रहवाक्यैः सह कुर्मः। अत्र प्रथमं समस्तपदं वर्तते सप्ताहः
इति। अस्य विग्रहवाक्यं भवति सप्तानाम् अहनां समाहारः इति। अतः सप्ताहः इति पदस्य मेलनं सप्तानाम् अहनां समाहारः इत्यनेन विग्रहवाक्येन सह कुर्मः। द्वितीयं समस्तपदं वर्तते शताब्दी इति। अस्य विग्रहवाक्यं भवति शतस्य अब्दानां समाहारः इति। अतः शताब्दी इति समस्तपदस्य मेलनं शतस्य अब्दानां समाहारः इत्यनेन विग्रहवाक्येन सह कुर्मः। तृतीयं समस्तपदं वर्तते त्रिपथम् इति। अस्य विग्रहवाक्यं भवति त्रयाणां पथां समाहारः इति। अतः त्रिपथम् इति समस्तपदस्य मेलनं त्रयाणां पथां समाहारः इत्यनेन विग्रहवाक्येन सह कुर्मः। चतुर्थं समस्तपदं वर्तते चतुष्पथम् इति। अस्य विग्रहवाक्यं भवति चतुर्णां पथां समाहारः इति। अतः चतुष्पथम् इति समस्तपदस्य मेलनं चतुर्णां पथां समाहारः इत्यनेन विग्रहवाक्येन सह कुर्मः। पञ्चमं समस्तपदं वर्तते पञ्चनदम् इति। अस्य विग्रहवाक्यं वर्तते पञ्चानां नदीनां समाहारः इति। अतः पञ्चनदम् इति समस्तपदस्य मेलनं पञ्चानां नदीनां समाहारः इत्यनेन विग्रहवाक्येन सह कुर्मः। पश्यन्तु, अत्र कश्चन विशेषः वर्तते। द्विगुसमासः कुत्र न भवति? यदा पूर्वपदं संख्यावाचकं भवति परन्तु समाहारस्य बोधः न भवति तदा द्विगुसमासः न भवति। तत्र तत्पुरुषः अथवा बहुव्रीहिः समासः भवति। यथा सप्त ऋषयः, सप्तर्षयः। अत्र पूर्वपदं सप्त इति संख्यावाचकं वर्तते। उत्तरपदं ऋषयः इति वर्तते। एते ऋषयः समाहारस्य द्योतकाः न सन्ति। अतः अत्र द्विगुसमासः न भवति, अपितु तत्पुरुषसमासः भवति। द्विगुसमासः एकवचने भवति। ऋषयः इति बहुवचने वर्तते। अतः एषः तत्पुरुषसमासः वर्तते। एवमेव त्रयः देवाः, त्रिदेवाः, पञ्चानां छात्राणां पञ्चछात्राणाम् इति। एतेषु द्विगुसमासः न भवति। अत्र तत्पुरुषसमासः भवति। अधुना अधोलिखितेषु समस्तपदेषु द्विगुसमस्तपदानि रेखाङ्कितानि कुर्मः। अत्र अनेकानि समस्तपदानि सन्ति। एतेषु द्विगुसमासस्य समस्तपदानि रेखाङ्कितानि कुर्मः। एतानि समस्तपदानि सन्ति: सप्तबालकाः, सप्तपर्णी, अष्टाध्यायी, अष्टवादने, चतुर्युगम्, चतुर्मुखानि, नवरत्नम्, नवरात्रम्, नवदिनानि, चतुर्वेदम्, अष्टाङ्गम् इति। अस्माभिः ध्यातव्यम् यत् एषः नियमः सर्वदा स्मरणे भवेत् यत् द्विगुसमासः एकवचनान्तः भवति इति। सप्तबालकाः इति समस्तपदे किं वचनं वर्तते? सप्तबालकाः इति समस्तपदे बहुवचनं वर्तते। समाहारद्विगुः एकवचने भवति इति अस्माभिः पूर्वं पठितं खलु? अतः सप्तबालकाः इति पदे द्विगुसमासः नास्ति। तर्हि सप्तबालकाः इति पदे कः समासः वर्तते? सप्तबालकाः इति पदे तत्पुरुषसमासः वर्तते। द्वितीयं समस्तपदं वर्तते सप्तपर्णी इति।
सप्तपर्णी इति पदे कः समासः वर्तते? सप्तपर्णी इति पदे द्विगुसमासः वर्तते। यतोहि सप्तपर्णी इति समस्तपदम् एकवचने वर्तते। पूर्वपदं संख्यावाचकं च वर्तते। अस्य विग्रहवाक्यं सप्तानां पर्णानां समाहारः इति भवति। अतः सप्तपर्णी इति पदं रेखाङ्कितं कुर्मः। तृतीयं समस्तपदं वर्तते अष्टाध्यायी इति। अष्टाध्यायी इति पदे कः समासः वर्तते? अष्टाध्यायी इति पदे द्विगुसमासः वर्तते। अष्टानाम् अध्यायानां समाहारः इति विग्रहवाक्यं वर्तते। अतः अष्टाध्यायी इति पदं रेखाङ्कितं कुर्मः। चतुर्थं समस्तपदं वर्तते अष्टवादने इति। अष्टवादने इत्यत्र कः समासः वर्तते? अत्र बहुव्रीहिसमासः वर्तते। यतोहि अष्टौ वादनानि यस्मिन् तत् इति विग्रहवाक्यं वर्तते। अत्र पूर्वपदं संख्यावाचकं वर्तते, परन्तु समाहारार्थः न अस्ति। अतः अत्र द्विगुसमासः नास्ति। पञ्चमं समस्तपदं वर्तते चतुर्युगम् इति। चतुर्युगम् इत्यत्र कः समासः वर्तते? चतुर्युगम् इत्यत्र द्विगुसमासः वर्तते। यतोहि चतुर्णां युगानां समाहारः इति विग्रहवाक्यं वर्तते। समाहारार्थकः एकवचनान्तः वर्तते इति कारणेन अत्र द्विगुसमासः अस्ति। अधुना चतुर्युगम् इति पदं रेखाङ्कितं कुर्मः। षष्ठं समस्तपदं वर्तते चतुर्मुखानि इति। चतुर्मुखानि इत्यत्र कः समासः वर्तते? चतुर्मुखानि इत्यत्र तत्पुरुषः वर्तते। यतोहि चत्वारि मुखानि इति विग्रहवाक्यं भवति। अत्र समाहारार्थः न अस्ति। अतः एषः तत्पुरुषसमासः वर्तते। सप्तमं समस्तपदं वर्तते नवरत्नम् इति। नवरत्नम् इति पदे द्विगुसमासः अस्ति। यतोहि नवानां रत्नानां समाहारः इति विग्रहवाक्यं वर्तते। तथा च पूर्वपदं संख्यावाचकम् अस्ति। समस्तपदं च एकवचने वर्तते। अतः एषः द्विगुसमासः वर्तते। अधुना नवरत्नम् इति पदं रेखाङ्कितं कुर्मः। अष्टमं समस्तपदं वर्तते नवरात्रम् इति। नवरात्रम् इति पदे कः समासः वर्तते? अत्र द्विगुसमासः वर्तते। यतोहि नवानां रात्रीणां समाहारः इति विग्रहः भवति। अत्र पूर्वपदं संख्यावाचकं वर्तते। समस्तपदम् एकवचने च वर्तते। अतः अत्र द्विगुसमासः अस्ति। अधुना नवरात्रम् इति पदं रेखाङ्कितं कुर्मः। नवमं समस्तपदं वर्तते नवदिनानि इति। नवदिनानि इत्यत्र कः समासः वर्तते? अत्र तत्पुरुषसमासः वर्तते। यतोहि समस्तपदं बहुवचनान्तं वर्तते। द्विगुसमासः तु एकवचनान्तः वर्तते। दशमं समस्तपदं वर्तते चतुर्वेदम् इति। चतुर्वेदम् इति समस्तपदम् एकवचनान्तं वर्तते। अतः अत्र द्विगुसमासः अस्ति। अधुना चतुर्वेदम् इति पदं रेखाङ्कितं कुर्मः। अन्तिमं समस्तपदं वर्तते अष्टाङ्गम् इति। अष्टाङ्गम् इत्यत्र कः समासः वर्तते? अष्टाङ्गम् इत्यत्र द्विगुसमासः वर्तते। यतोहि अष्टानाम् अङ्गानां समाहारः इति विग्रहवाक्यं वर्तते। अतः अत्र
द्विगुसमासः वर्तते। अधुना अष्टाङ्गम् इति पदं रेखाङ्कितं कुर्मः। मित्राणि, अस्माभिः अधीतं यत् द्विगुसमासे पूर्वपदं संख्यावाचकं भवति इति, यथा पञ्चगवम् इति। द्विगुसमासे समस्तपदं समाहारस्य द्योतकं वर्तते, यथा पञ्चानां गवां समाहारः पञ्चगवम् इति। समाहारद्विगुसमासः एकवचनान्तः भवति, यथा पञ्चगवम् इति। द्विगुसमासस्य द्विवचनं बहुवचनं न भवति। यदा पूर्वपदं संख्यावाचकं भवति परन्तु समाहारस्य बोधः न भवति, तदा द्विगुसमासः न भवति। तत्र तत्पुरुषः अथवा बहुव्रीहिः समासः भवति, यथा सप्तर्षयः इति। अत्र तत्पुरुषसमासः वर्तते। एवम् अनेन सह तृतीयाध्यायस्य ख-भागः समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। भवतु तावत् शुभमङ्गलम्। धन्यवादः।